Namamsi. I present to you all with great pleasure my conversations with Padmasri Vidushi Jayalakshmi Mahodaya, who runs the world's one and only Sanskrit daily newspaper named Sudharma. This Sanskrit paper is from the city of Mysore. I intended to have this conversation with Jayalakshmi Mahodaya in English so that many of you can understand, but we ended up speaking in Sanskritam, which was more natural to us than speaking in English. Though the conversation is in Sanskritam, I will be giving the English subtitles everywhere. I sincerely request all of you to watch this interesting conversation and to share this video with many people so that more and more support is poured onto this Sanskrit daily. All your support is definitely needed for this noble work. Many great scholars have been supporting this paper without expecting anything in return, but with the only intention to have Sanskrit as a language of the masses and not just as a scholar's language. Apart from the support of the scholars, the support of the masses is also very much needed. So I hope you all will support Sudharma by watching this video to understand more about it and also to know how you can support this paper in your own way. Do share it with many people and groups so that Sudharma receives great support from huge number of people. I keep asking you to share my videos, but this time it's an extremely heartfelt request. I hope you all will support. Namaste Mahodaya. Namaste. अत्र जयलक्ष्मी महोदया अस्ति. सा सुधर्मा इति एका संस्कृत दिनपत्रिका अस्ति. तस्याः किं सम्पूर्णं सा एव सम्पश्यति. पद्मश्री पुरस्कारमपि प्राप्तवती अस्ति. तस्याः इदानीं किञ्चित् सुधर्मा दिनपत्रिकायाः विषये जानीमः. धन्यवादः. नमस्ते भगिनी. नमस्ते महोदये. पत्रिकायाः आरम्भः कथम् अभवत् इति किञ्चित् वदतु. इदानीम् आङ्ग्लभाषायां वदामि. किञ्चित् 1970 तद् समये प्रारम्भः अभवत्. जुलै 15 दिनाङ्के. अत्र मैसूरुनगरे एव श्रीमन्महाराज संस्कृतपाठशाला अस्ति. तन्मध्ये एव IFS वरदाचार्यः मीमांसकप्राध्यापकः आसीत् महोदयः. तेन हस्तेन इदानीम् उद्घाटनम् अभवत्. प्रथमसंस्थापकसम्पादकः पण्डिता गीर्वाणवाणीभूषणं विद्यानिधिः वरदराज अय्यङ्गार्यः. तेन सम्पादनं 20 वर्षात् पर्यन्तं जातम्. वरदराज अय्यङ्गार्यः भवत्याः श्वशुरः अस्ति. मां स्नुषा. भवत्याः विवाहात् पूर्वमेव आरब्धं खलु? आमामां 1970 इति उक्तवती खलु. तन्मध्ये तदनन्तरं भवती आगत्य अहं 1992 मध्ये आगतवती अत्र. श्वशुरात् भवती शिक्षितवती सर्वं? नास्ति, अहं न दृष्टवती एव. अनन्तरमेव शिक्षितवती. आमाम्. तत्पूर्वमपि इदानीम् अष्टमकक्षायां नवमकक्षायां इदानीं दशमकक्षापर्यन्तमपि अहम् अध्ययनं कृतवती. तत् केवलं पाठ्यक्रमः आसीत् खलु, तन्मध्ये एव. तदनन्तरमपि द्वितीय PUC मध्ये अपि आसीत् संस्कृतस्य विषये. अनन्तरं किञ्चित् सम्भाषण 10 दिनपर्यन्तं भवति खलु सम्भाषणशिबिरं, तत्र गतवती आसीत्. परन्तु एतावत् सम्पूर्णतया एका पत्रिका अस्ति इति एव न ज्ञातमेव मया. अनन्तरमेव विवाहानन्तरमेव एतत् सम्पूर्णम् अत्रैव आगत्य एव ज्ञातवती मया. भवती अपि विदुषी अस्ति खलु? भवती पाठशालायां पठितवती? आमाम्. इदानीं तद् पूर्वं नास्ति. इदानीम् आगत्य अत्र आगत्य एव श्रीमन्महाराज संस्कृतपाठशालायाम् अधीतवती. अत्र व्याकरणमध्ये. अद्भुतम्. इदानीं पत्रिकायाः विषये कथं भवति? सुधर्मा पत्रिका प्रतिदिनम् आगच्छति. ये
सब्स्क्रैब् कुर्वन्ति तेभ्यः प्रतिदिनं पोस्ट् द्वारा आगच्छति। आमां पत्रालयद्वारा एव आगच्छति। सम्पूर्णं भारते इदानीं गच्छति प्रतिदिनं सुधर्मा। ई पेपर् अपि अस्ति विदेशानां कृते, विदेशीयानां कृते ई पेपर् मध्ये अपि अवगन्तुं शक्यन्ते। अत्र कथं भवती प्रिण्टिङ्ग् सर्वं करोति, एडिटिङ्ग्, प्रिण्टिङ्ग्? यतः प्रतिदिनं बहु कार्यं भवति। आमां सत्यम्। इदानीम् अस्माकं तु संस्कृतपत्रिका खलु, तदर्थम् इदानीम् अन्यान्यविषयानि ये न इच्छन्ति, इत्युक्ते एतत् अपघातविषयः भवतु नाम एतत् सर्वं मास्तु अस्माकं कृते। एतत् सांस्कृतिकस्य, नो चेत् भारते अन्यदेशानां कथं सम्बन्धः भवति, तावद् विषयानि वयं स्वीकृत्य एव कुर्मः। अस्माकं तु प्रधानसम्पादकः विद्वान् डॉक्टर HV नागराजराव महोदयः अस्ति। नन्तरं विद्वान् डॉक्टर TV सत्यनारायण महोदयः, विद्वान् डॉक्टर VD हेगडे महोदयः, विद्वान् HM सुधीरः, विद्वान् श्रीवत्साचार्य, बहवः सन्ति। अस्माकम् इदानीं संयोज्य सर्वे कुर्मः। अहं तु एका एव नास्मि, परन्तु सर्वे इदानीं तेषाम् एव सहायेन एव संस्कृतस्य इदानीं सुधर्मा पत्रिका प्रतिदिनं प्रचलति। बहवः विद्वांसः सन्ति, परन्तु एतावत् पर्यन्तम् इदानीं किं वदामि, पर्याप्तं नास्ति। एतत् बहु कार्यं भवति खलु। इदानीं पुटद्वयमेव अस्ति, तदर्थम् इतोपि करणीयं, संख्या अपि अधिकः करणीयं खलु। तदर्थम् इदानीं एतत् इतोपि अधिकः भवतु नाम वर्णमयं कर्तुमपि इच्छामः। तदर्थं so many scholars are supporting the paper, but still lot more support is needed. Yes. बहु साहाय्यं तु आवश्यकं भवति प्रतिदिनं। It's not a monthly or weekly, it's a daily paper. So कथं प्रतिदिनं कोऽपि लिखति, तदनन्तरं कोऽपि तस्य प्रूफ्? वयं सर्वे लिखामः। इदानीम् एकैकस्य विषये एकैकः इदानीं चित्वा एव वयं कुर्मः। इदानीम् एकैकस्य कृते विदेशवार्ताः, अन्येकः लिखति क्रीडावार्ता, अन्येकः कोऽपि सन्ति चेत् सांस्कृतिकविषये लिखामः, मुख्यवार्ता अपि भवति। तथा वयं विभागं कृत्वा एव वयं कुर्मः। नो चेत् सर्वं संयोज्य सम्यक् न भवति खलु। एकैकस्य वार्ता सर्वे लिखन्ति चेत् एकम् एव भवति खलु। तदर्थं वयं विभागं कृत्वा एव लिखामः सर्वे। केवलं वार्ता भवति वा अन्यविषयः अपि? न इदानीं धारावाही अपि सप्ता इति सङ्गीतविषये लिखितवान् विद्वान् डॉक्टर जगन्नाथः। सा महोदयः ओरिएंटल रिसर्च इंस्टिट्यूट प्राच्यविद्यासंशोधनालये विद्वान् आसीत्। तत्र संशोधकः, ज्येष्ठसंशोधकः, सः अपि बहवः इदानीं कृतीनां रचितवान्। तदर्थम् अस्माकं कृते अपि तस्य कृपया सप्त इति धारावाही सङ्गीतविषये आगतम्। इदानीमेव सम्पूर्णम् अभवत्। एकैकस्य कविपरिचयः भवति, कथा भवति। अनन्तरम् इदानीं कृष्णजन्माष्टमी ह्यः एव अभवत्। तस्मिन् विषये कृष्णजन्माष्टमी विषये कृष्ण इत्युक्ते बहु इदानीं विषयाः सन्ति खलु। तदर्थं तस्य विषये अपि भगवद्गीता इदानीम् एकस्मिन् दिने एक भगवद्गीता इति मत्वा वयं लिखामः। विद्वान् डॉक्टर VD हेगडे अस्ति खलु, सः राजकीय विश्लेषकं, तत्तु संस्कृते लिखति। एतत्तु सम्यक् भवति। तत् यदि ते पठन्ति खलु, तदा अस्माकं संस्कृते कथम् इदानीं विश्लेषणं कुर्मः इति ज्ञातुं शक्यते। तत्र सम्यक् भवति। तदपि इदानीं विषयाः बहवः सन्ति संस्कृते। संस्कृते तु सागर एव वयं वदामः खलु। So here Jayalakshmi Mahodaya said that this paper was started by her father-in-law Sri Varadaraja Iyengar, who himself was a Sanskrit scholar. Just to add to this, when Jayalakshmi Mahodaya's father-in-law Sri Varadaraja Iyengar launched the Sanskrit newspaper,
Huge amount of greetings poured in from all over the world. So across the globe, people welcomed this initiative. It's been 54 years now and the daily Sanskrit newspaper is still going strong. An interesting and very inspiring fact is that even during the time when Prime Minister Indira Gandhi had declared a state of emergency, Sudharma was still going on without any disruption. During the time of emergency, the freedom of speech and expression of the citizens was curtailed. As per the regulations, officials would come to Sudharma office and check the contents of the paper. If the officials were not able to read Sanskrit, they would bring someone who would read and translate the content. Even during such difficult phases, Sudharma persisted. प्रतिदिनम् एवं भागं कृत्वा एकैकं विषयं लिखति तदनन्तरं कोऽपि प्रूफ् रीडिङ्ग् करोति आमां सत्यं श्रीवत्साचार्या इति अन्या गायत्री भगिनी अपि आगच्छति अत्र विदुषी सा अपि महाराणी महाराजा संस्कृत कालेज् मध्ये एव सा शिक्षिका आसीत् सा अपि अत्र आगत्य एकैकदा सा करोति सा अपि तदनन्तरं DTP करणीयं न पूर्वमेव DTP करणीयं नन्तरं सर्वं पुटं कृत्वा नन्तरं वयं प्रूफ् रीडिङ्ग् तत् परिष्कारं भवति नन्तरं परिष्कारानन्तरम् एव मुद्रणार्थं गच्छति अनन्तरं तदनन्तरं पोस्ट् आफीस् नीत्वा आमां एतत्तु इदानीं अस्माकं तु विभागाः भवन्ति खलु मैसूरुनगरं चेन्नैनगरं भवति बेङ्गळूरुनगरम् इदानीम् उत्तरभारते दिल्ली गुजरात् मध्ये एतत् सर्वं वयं सम्पुटीकृत्वा वयं अड्रेस् सर्वं सङ्केतं स्थापयित्वा एव दातव्यं भवति एतत्तु लाङ्ग् प्रोसेस् इति वदामः खलु तावत् भवति एकैकवारमपि अड्रेस् प्रतिदिनं भवति एतावत् कार्यं प्रतिदिनं भवति तदर्थमेव 4-5 जनाः अत्र आगत्य एव कुर्वन्ति तत्र इदानीम् आहत्य कति ग्राहकाः सन्ति ग्राहकाः तु 5,000 सन्ति नन्तरम् इदानीं रिजिस्टर्ड् पार्सल् इति अपि भवति किमर्थं चेत् इदानीं कोऽपि हैदराबाद् नगरे न भवति परन्तु तत्र ग्रामे एव वसति तत् प्रतिदिनं गन्तुं न शक्नुवन्ति इति कारणात् ते रिजिस्टर्ड् पार्सल् द्वारा मासे एकैकदा सम्पूर्णं सुधर्मायाः पत्रिकां वयं एकदा एव प्रेषयिष्यामः तदपि भवति ई पेपर् अपि अस्ति खलु इतोपि अधिकः भवति एतत् 5,000 एतत् प्रतिदिनं वयं प्रेषयामः तद्विहाय ई पेपर् कृते अस्ति उत्तमं तावन्तः जनाः न इदानीं 100,000,000 जनाः भारते सन्ति परन्तु किमपि न पश्यामः चेत् न्यूनं सर्वेपि सुधर्मा पत्रिकायाः ग्राहकत्वं स्वीकुर्वन्तु इति अहं प्रार्थयामि किमर्थं स्वीकरणीयम् इति अपि भवति प्रश्नः अत्र तु प्रतिदिनं संस्कृतस्य विषये वयं ज्ञातुमपि इच्छामः एतत् शक्यते नन्तरं एतद् अहम् उक्तवती खलु पूर्वमेव राजकीयविश्लेषणम् अपि ज्ञातुमपि कथम् इदानीं लेखितुं शक्यते तन्त्रज्ञानस्य विषये कथम् इदानीम् उड्डयनं भवति एतत् क्षिपण्याः इदानीं राकेट् एतत् इंग्लिश् मध्ये वा हिन्दी मध्ये वा कन्नड भाषायां एतत् तमिळ् मध्ये वा भवति परन्तु संस्कृते क्षिपणी इत्युक्ते एव संस्कृतभाषा एतत् अस्मिन् विषये कथम् इदानीं भवति संस्कृतभाषायां कथं भवति इति ज्ञातुं प्रतिदिनम् अपि तत्र टच् भवति इति वदामः खलु कम्युनिकेशन् कथं भवति इदानीं सर्वदा वयं संस्कृते एव वक्तुम् अन्यः कोऽपि तत्र स्थातव्यं भवति परन्तु अत्र प्रतिदिनं वयं पठामः चेत् सम्यक् ज्ञातुमपि शक्नुवन्ति नूतन
पदाः अपि इदानीं लभ्यते तत्र। आं बहु सत्यं। मम समीपे छात्राः पठन्ति, परन्तु कतिचन वर्षाणाम् अनन्तरं विस्मरणं भवति। बहवः पृच्छन्ति अपि, अहं व्याकरणं जानामि, पूर्वं वदामि स्म, इदानीं वक्तुं कोऽपि नास्ति इति। तादृशजनेभ्यः सुधर्मा पत्रिका साहाय्यं करोति। प्रतिदिनं तावत् इदानीं दीर्घमपि न भाषा भवति। एतद् एकैक अस्माकं तु यदि इण्डियन् एक्स्प्रेस् वा कोऽपि इदानीम् अन्यान्य पत्रिकाः सन्ति खलु, तद्विषये यदि ज्ञातुं यदि पठामः चेत् दीर्घं भवति। अत्र तु विषयाः सङ्ग्रहं कृत्वा वयं स्थापयामः खलु, तदर्थम् इदानीं विषयः अपि ज्ञातुं शक्यते, नूतन अपि इदानीं पदाः अपि ज्ञायते अत्र। अनन्तरं कतिचन लेखाः सरलभाषायामपि भवन्ति। सत्यं, सर्वेपि अवगन्तुं, यद्यपि अन्यः विषयः इत्युक्ते इदानीं यदि लेखनं लेखितुं शक्यते चेत् ते अपि लिखित्वा अस्माकं प्रति प्रेषयति चेत् वयमपि तत्र प्रकाशितुं शक्यते। तदेव अहम् इदानीं प्रोत्साहः अपि भवति। निश्चयेन मम छात्रेभ्यः इतः परं वदामि, सुधर्मा पत्रिकायाः कृते लिखन्तु इति। So speaking about the number of subscribers, Jayalakshmi ji said it's only 5,000 something for the physical paper which gets distributed only in India, which is such a tiny percentage when we take the huge population of India into consideration. And do you know from which state maximum number of memberships are from? Make a guess and put it in the comments. I will tell the answer at the end of the video. But we definitely need more people to subscribe for the physical paper to keep the paper going. I request all of you to come forward and take the subscription. The subscription price is very nominal. It is rupees 600 if you choose regular post and rupees 1200 for registered post for 1 year. In the description, I have given the link through which you can subscribe for the paper. Please go ahead and subscribe. Also do spread the word. Talking about the e-paper, in 2008 some software engineers went to Sudharma's office out of curiosity, and then they proposed to make an e-version of the paper. In no time they prepared the e-version, and then there was a huge surge in the readership. Initially readership came from only 10 countries, soon it grew to 25 countries, and now readership comes from 100 countries. Currently there are 1 lakh plus readers of the e-paper from across the world. Now you may ask, why should I subscribe to Sudharma? What will I get from it? One thing is, whether you know or don't know Sanskritam, by subscribing to the paper you are helping in retaining the world's only Sanskrit newspaper, and thus you are contributing to the thriving of Sanskritam language itself. The other thing is, by reading the articles and news and stories and many other interesting things on the paper, you stay in touch with the language. This is especially for people who have learnt the grammar but want to learn to speak in Sanskritam. So many people have told me that they have learnt the grammar but are unable to speak because they do not have anyone to speak to. Now I cannot go on speaking with everyone all the time, nor can others who are able to speak in Sanskritam. So the best option for people who know the grammar or even just the basics of the language and want to develop speaking or understanding abilities, or even just want to stay in touch with the language, so the best option for them is to subscribe to Sudharma paper. Also, by reading this paper you will learn lot of new Sanskrit words. As Jayalakshmi Mahodaya mentioned, when a rocket was launched, the news was reported in Sudharma. The word Kshepani was used there. So you will come to know that rocket is called Kshepani in Sanskritam. Like this, you can strengthen your vocabulary. Another speciality of Sudharma paper is they do not use English words, nor do they borrow words from Kannada or other regional languages. They use proper Sanskritam words. For example, the word Vyakshepaha is used for postponement.
Prapatra is used for ticket, Paripatra for circular, Adhipatra for gazette, Pratipatra for reply. Like this, they use proper Sanskrit words. Since great scholars like Dr. H.V. Nagaraj Rao, Dr. T.V. Satyanarayana, Dr. V.D. Hegde are all involved in this paper, you get to read the articles written by great scholars, and that will definitely help you in improving your Sanskrit language skills. So do consider subscribing to Sudharma. How to subscribe? Just go to this link. You will get it even if you just Google Sudharma Sanskrit newspaper. Go to the subscription section and choose physical paper if you are in India. If not, choose e-paper. Now let's move on to the conversations. अन्यदेकं विषयं वक्तव्यम् इदानीमेव इयं सम्प्रति वार्ताः श्रूयन्ताम् आकाशवाण्यातः आगच्छति खलु तदपि सुधर्मायाः कार्यमेव एवं वा आमां तद् सः संस्कृत एडवाइजरी कमिटी मध्ये नामिनेट वरदराज तत्समये एव सः इदानीम् आकाशवाण्यां वार्ताः वा कोऽपि इदानीं संस्कृतसम्बद्धविषये कोऽपि कार्यक्रमः प्रचलतु इति तस्य विज्ञापना आसीत् तदनन्तरम् एव 1974 मध्ये एव प्रारम्भः एतावत्पर्यन्तं प्रचलत् अस्ति इदानीमपि इदानीं दूरदर्शिनी मध्ये अपि आगच्छति Sudharma is not just printing Sanskrit newspapers, but also it does various activities for promotion and propagation of Sanskritam. Have you ever heard of Sanskrit Film Festival? Well, Sudharma did take up this initiative, and as a part of their 38th year celebration, they organized a special Sanskrit Film Festival for school children. By creating this engaging platform, they helped school children connect with the Sanskrit language through the medium of cinema. Another very important contribution from Sudharma that Jayalakshmi Mahodaya mentioned, but I wish to say more about it, is that these words most of you have heard. Iyam Akashavani Samprati Vartaha Shruyantam. This is how the Sanskrit news starts in the Akashvani, the All India Radio. And the person who started the Sanskrit news in All India Radio is Vidwan Varadaraja Iyengar, the founder of Sudharma Sanskrit newspaper. During his tenure as a member of the Central Advisory Committee, during the inaugural meeting of the committee itself, he proposed having Sanskrit news aired daily through All India Radio. Only very few people supported his idea, and many people opposed his idea, stating time constraints for such programs. But Sri Varadaraja Iyengar remained persistent, and finally he made it happen. And nationwide, this Sanskrit news was extremely well received and appreciated. Dr. Baladevanand Sagar, who read the news and who is very popular for reading Sanskrit news, before starting his journey as a Sanskrit news reader, actually came to Mysore to take the blessings of Sri Varadaraja Iyengar. Initially, only 5 minutes at 9 in the morning was allowed for this Sanskrit news on All India Radio, but it was so well received by the public that another 10 minutes was allotted for this at 6 in the evening. And later the Delhi section of Doordarshan introduced Sanskrit news on television too, which is continuing even to this day. अनन्तरं महोदया पद्मश्री पुरस्कारं प्राप्तवती अस्ति कः आसीत् तत्समये रामनाथ कोविंद तद् अनुभवं कृपया वदतु प्रथमतया पद्मश्री एतत्तु बृहत् पुरस्कारः परन्तु वयं न जानीमः इदानीं लभ्यते इति तु न ज्ञातमेव तद्दिने तु वयं महोदयः अपि तस्य कार्यं कृतवान् आसीत् अहमपि मम मित्रम् आगतवती अत्र तदर्थम् अहं सम्भाषणे एव निरतः वयं आसीत् परन्तु तदनन्तरम् एव ज्ञातं दूरदर्शनात् दूरदर्शनात् एव भवती ज्ञातवती आमाम् कोऽपि दूरवाणीं कृत्वा भवतः नाम अपि अस्ति इति महोदयस्य नाम इति उक्तवान् परन्तु मम नाम
गच्छति इति तु न ज्ञातं मया। एतत्तु आश्चर्यं। वदतु तत्र कथम् आसीत् अनुभवः? सम्यक् आसीत्। मोदी नरेन्द्र मोदी महोदयः प्रधानमन्त्री बहु प्रोत्साहनं कृतवान्। इदानीम् अहं यदा नमस्कारं कर्तुम् अहं उत्सुका अभवत् तत्समये सा मास्तु कदापि कुत्रापि इदानीं भवती तथा न करणीयम् इति। अनन्तरं यदा कदापि कष्टं भवति एव सर्वदा, परन्तु तत्समये भवती सर्वदा भवती एव प्रोत्साहनम् एव रीत्या एव भवतु इति सः उक्तवान्। तदेव मम इदानीमपि कार्ये इदानीं रतः अस्मि। सर्वेषां कृपया एव इदानीं प्रचलति इति एव वक्तुम् अहम् इच्छामि। तावदेव। मोदी महोदयेन सह अपि भवती इदानीम् अत्र महोदयः योग सम्बद्धविषये आगतवान् आसीत्। अत्र महोदयः तत्समये अपि संस्कृत आमां प्रधानमन्त्री सन्मान्य श्री नरेन्द्र मोदी महोदय अत्र आगत्य, अत्र इत्युक्ते तत्र कार्यक्रमे संस्कृतिनगर्यां सुधर्मा इदानीमपि प्रचलति इति एकवाक्यमपि तत्र कार्यक्रमे भाषणं कृतवान् आसीत्। तावत् प्रधानमन्त्री महोदयः एतत् अस्माकं कृते प्रोत्साहः एव। प्रधानमन्त्रिणः मनसि सुधर्मा विषये बहु गौरवमस्ति इति ज्ञायते। वयं तु तस्य आभारी इति वदामि। तस्य रेकग्निशन् दत्तवान्, तद् बहु उत्तमं कार्यम् अभवत्। अनन्तरं राष्ट्रपतिमहोदयेन सह अपि उक्तवती। राष्ट्रपतिमहोदय इदानीं सम्भाषणं न अभवत्। किम् इत्युक्ते तत्समये कोरोना आसीत् खलु, तदर्थं किञ्चित् मेलनं न अभवत्। तावदेव इदं यदा अहं गतवती स्वीकर्तुं तावदेव इदानीम् उत्तमं कार्यं भवती करोति तावदेव उक्त्वा एव अहं तत्र निर्गमनं भवत्। तदनन्तरं किमपि न मेलनं वा सम्भाषणं न अभवत् तन्मध्ये, परन्तु सम्यक् आसीत्। वक्तुमेव न वाक्य एव न लभ्यते इदानीम्। एतत् वयं द्रष्टुं शक्नुमः वा भवत्याः प्रशस्ति? अत्र एतत् एकं पदकम् अस्ति। एतत् पद्मश्री इति लिखितमस्ति। बहु सुन्दरम्। अहं प्रथमवारं पद्मश्री पुरस्कारं पश्यन्ती अस्मि। मम एव बहु सन्तोषः भवति हस्ते ग्रहीतुम्। उपविश्य एव दृश्यते। अत्र पद्मश्री इति अस्ति द्वयम्, एकं सम्पत्कुमार महोदयस्य, एकं जयलक्ष्मी महोदयायाः। मम रोमाञ्चनं भवति हस्ते पद्मश्री ग्रहीतुं। तद्विहाय एकं प्रशस्तिपत्रमपि प्राप्तवती खलु, बृहत् प्रमाणपत्रं। बहु सम्यक्। It was a great gesture by the Government of India to have conferred the Padmasri Award to this couple, late Sri Sampath Kumar and his wife Srimati Jayalakshmi. In 2021, the Padmasri was awarded to them. The Padmasri Award presentation ceremony was supposed to happen in March but was delayed due to the pandemic. And very sadly, in June 2021, before he could receive the Padmasri Award, Sri Sampath Kumar Mahodaya passed away due to heart attack. Vidushi Srimati Jayalakshmi ji received her award. She shared with me that when she was about to bow down to the feet of Modi ji, he said, "Don't bow down to anyone, you're doing a great job. You might face challenges and difficult times, but never give up on what you're doing." And these words of Modi ji have really motivated her. कथं सर्वेपि एतस्याः पत्रिकायाः कृते साहाय्यं कर्तुं शक्नुवन्ति? प्रथमतया ग्राहकत्वं स्वीकरणीयं, अनन्तरम् अस्माकं प्रकाशनमपि भवति। सुधर्मायाः सुधर्मा प्रकाशनम् इति अस्ति। तन्मध्ये वयं
इदानीं भवत्याः मातुः अपि लिखितवती तत्र कथाः अपि सन्ति श्री विश्वास महोदयः संस्कृतभारत्याः महाभारतस्य विषये बहवः कथाः सन्ति तन्मध्ये कथा अपि लिखितवान् अस्ति अनन्तरं पुस्तकानि वयं प्रकाशयिष्यामः तदपि स्वीकर्तुं शक्नुवन्ति संस्कृतपुस्तकानि एव वा अथवा अन्य कन्नडभाषायामपि अस्ति संस्कृतकन्नडा अपि अस्ति संस्कृत इंग्लिश अपि अस्ति संबद्धविषयाः पुस्तकानि लभ्यन्ते अन्यान् कथं साहाय्यं इदानीं डोनेशन् अपि स्वीकर्तुं शक्नुवन्ति वयं अस्माकं वेब्सैट् तु sudharmasamskritdaily.in इति ईमेल् अस्ति sudharma.sanskritdaily@gmail.com इति अहं डिस्क्रिप्शन् मध्ये सर्वमपि स्थापयामि लिङ्क् सर्वं ये साहाय्यं कर्तुम् इच्छन्ति कृपया कुर्वन्तु मम माता अत्र पूर्वं लिखति स्म अनन्तरं तस्याः एकं पुस्तकं सुधर्मप्रकाशनं तत् बालकथाः इति तदर्थं सा पुरस्कारं प्राप्तवती राज्यपालात् कर्णाटका गवर्नर् दत्तवान् पुरस्कारं बहु उत्तमपुस्तकानि अपि अत्र प्रकाश्यन्ते सर्वे कृपया पश्यन्तु इदानीम् अन्यद् एकं विषयं वयं सर्वे जानन्ति इदानीं पञ्चाङ्गम् इति सर्वे परन्तु अस्माकं संस्कृते पञ्चाङ्गं तु संस्कृतस्य एव भाषा मध्ये परन्तु इदानीं लभ्यते अन्य भाषायां मध्ये इत्युक्ते हिंदी मध्ये लभ्यते तमिळ् मध्ये लभ्यते तेलुगु मध्ये लभ्यते कन्नडा भाषायामपि लभ्यते परन्तु प्रथमतया प्रप्रथम संस्कृत दिनदर्शिनी अस्माकं सुधर्मायाः अस्मिन् कैलेंडर इत्युक्ते दिनदर्शिन्यां सर्व पर्व सन्ति खलु एतदपि लभ्यते अहं दर्शयिष्यामि कथमिति तन्मध्ये सर्व आल् ओवर् इण्डिया तद् आदेशे कुत्र कुत्र इदानीं रथोत्सवः प्रचलति सर्व वयं स्थापयामः अत्र लभ्यते विषयाः इत्युक्ते कोल्लापुर महाराष्ट्र मध्ये कोल्लापुर इति अस्ति खलु एतत्तु विशेषः महालक्ष्म्याः क्षेत्रं पुण्यक्षेत्रं तन्मध्ये किरणोत्सवः इति प्रचलिष्यति वर्षे द्विवारं वा त्रिवारं वा इदानीं किरणोत्सवः तत्र प्रचलिष्यति किम् इत्युक्ते तत्र सूर्यकिरणः तस्याः पादोपरि भवति तत्र पतति सा किरणः तदपि अस्माकं दिनदर्शिन्यां लभ्यते हासदिनमिति लाफिङ्ग् डे तदपि अस्माकं अनन्तरं स्वातन्त्र्यार्थं ये इदानीं जीवनं स्थापितवन्तः तेषामपि इदानीम् अस्माकं धिङ्ग्रायाः वा भगत् सिंहस्य वा हुतात्मदिनम् इति इदानीम् अन्यान्यविषयाः सम्बन्धिताः दिनदर्शिन्यामपि लभ्यते एतत्तु बहु उपयोगः इदानीं जनवरी मासात् पूर्वमेव लभ्यते प्रारम्भः भवति 2025 कैलेंडर इदानीमेव लभ्यते इदानीं नास्ति डिसेम्बर् मासे लभ्यते वयं तु तत्र वेब्सैट् मध्ये स्थापयामः इदानीं कदा लभ्यते एतत् सर्वं तस्मिन् विषये तदा ये इच्छन्ति तेषां कृते अपि अमेरिका मध्ये अपि ये आगच्छन्ति इदानीं डिसेम्बर् मध्ये एव ते अपि स्वीकृत्य ते अनन्तरं कोऽपि गिफ्ट् दास्यति खलु तत्समये सङ्क्रान्तिः पर्व भवति खलु तत्समये इदानीं किमपि गिफ्ट् मध्ये दातुं न इच्छन्ति खलु तेषां कृते अपि एतत् पञ्चाङ्ग दिनदर्शिनी सौरमानः अपि भवति चन्द्रमानः अपि भवति सम्पूर्णं विवरणम् अस्माकं भारत्याः हिन्दुसंस्कृतिः किमस्ति तत् सम्पूर्णं विवरणं तत्रैव लभ्यते अपूर्वा दिनदर्शिनी अस्ति बहु उत्तमम् उपायनं भवति तद्विहाय अड्वर्टैस्मेण्ट् केषामपि कोऽपि व्यापारः अस्ति चेत् तन्मध्ये वयं स्थापितुं शक्यते कैलेंडर मध्ये अपि तदपि वयं सुधर्मा वेबसाइट मध्ये वयं प्रकाशयिष्यामः
The major challenges that Sudharma is facing are: 1. It is difficult to find people who can write articles for the paper. It's a daily paper, so you can imagine the amount of articles that will be needed. And since articles must be in Sanskritam, it is even more difficult to find people who can write well in Sanskrit. If you are able to write in Sanskrit, then please do consider contributing articles to this paper. Second challenge is to find advertisements. Any newspaper depends heavily on advertisements. Now Sudharma receives government ads once a month, but that is not sufficient. Though they wish to run the paper without ads, in their current financial situation, it is not possible. If you are a business owner, then do consider placing an ad in this paper. Third is, of course, they need more subscribers for the paper. Even if you know a little bit of Sanskritam, consider becoming a subscriber. Reading a little bit of Sanskrit every day will help you in improving your Sanskrit. Also, if you are already a subscriber and you forgot to renew your subscription, then please consider this as a reminder. They are aiming at making Sudharma a 4-page newspaper from the current 2-page newspaper. Also, they wish to make it a color paper instead of the current black and white paper. For this, a lot of support from the masses is needed, so kindly support to the extent that you can. How can you support? Of course, by subscribing to the paper, by placing ads in the paper, by contributing articles to the paper, by purchasing their products, which are their calendars and books published by them. Consider giving their calendars as a gift. It's actually very nice and serves as a great gift. You can also make donations to the organization if you wish to. And you can support them by sharing this video so that more and more people know about Sudharma and the effort they are putting in keeping this Sanskrit daily newspaper going. अन्यत् किमपि भवती वक्तुम् इच्छति वा? संस्कृतं भारत इत्युक्ते एव संस्कृतं भाषा संस्कृति। एतत् संस्कृतं भाषा इत्युक्ते संस्कृतं विश्वभाषा भवतु इति अस्माकम् इच्छा। संस्कृतभाषा इत्युक्ते नागराजराव महोदयः वदति, यदि इच्छति प्रीतिः भवति तदा एव संस्कृतभाषा। इदानीम् अस्माकं कृते अस्माकम् इति प्रीतिः यदा भवति तदा एव संस्कृतभाषा वा किमपि वा लभ्यते इति। तथा इदानीं करणीयम्। इदानीं संस्कृतस्य भाषा तु बृहदाकारः, सागरो इति वदामः खलु, तावत् संस्कृतभाषा। तत्र संस्कृतस्य अध्ययनं भवतु, प्रीतिः भवतु इति वदामि। नमामि संस्कृतं, नमामि भारतम्। बहु धन्यवादाः महोदय, बहु सम्यक् उक्तवती, सर्वमपि बहु सम्यक् उक्तवती। So I thank Jayalakshmi Mahodaya for giving her time. She is very busy. When I came here, so many people she was attending. She gave her time and she showed her Padmasri. So it was a real pleasure for me. Thank you so much. Dhanyawada. No. I have personally witnessed the hard work that this couple has been putting in running this paper and also in promoting Sanskritam. Even when I went there to record this interview with Srimati Jayalakshmi Mahodaya, she was so busy attending to so many things, and there were 1 or 2 people who came there to seek her guidance on how to go about learning Sanskrit. In spite of her busy schedule, she took the time to explain to the person on how to go about, and also was motivating him to learn Sanskritam. That really inspired me. And in her busy schedule, she took the time to record a small podcast with me. I'm extremely grateful for that. By the way, I have to tell you the answer to the question I had asked before. From which state does Sudharma have maximum number of subscribers? And the answer is Tamil Nadu. I hope you found this video interesting and useful. If you did, please do like this video. ಎಲ್ಲ ಭಾಷೆಗಳಲ್ಲಿ ಅದು ಸಿಗುತ್ತೆ. ನೀವು
10 ದಿನ 2 ಗಂಟೆ ಕಾಲ ಟೈಮ್ ಸ್ಪೆಂಡ್ ಮಾಡಿದ್ರೆ ಖಂಡಿತ ಬೇಸಿಕ್ ಆಗಿ ಮಾತಾಡ್ಬೋದು. ಆಗ ನಿಮಗೆ ಸ್ಥೂಲ ಪರಿಚಯ ಸೂಕ್ಷ್ಮವಾಗಿ